Yeah. श्री जय दत्त दिगम्बर जय साधु सन्ती जय त्वमेव माता च पिता च त्वमेवा त्वमेव बन्धो सकलान्तमेव त्वमेव विद्या त्वमेव त्वमेव सर्वम् मम एव काये च मनसेन्द्रे वा बुधात्मना वा प्रकृति स्वभाव करोमि यज्ञम् सकलम् परस्मै सदानन्दयति समर्पयामि मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृते गगनसदृशम् कस्य मस्यादिलक्ष्यम् हेतम् नित्यम् विमल वचलम् साक्षिभूतम् भावातीतम् त्रिगुणरहितं सद्पुरो नमामि on.